नमस्कार प्रिय साधक, आज हम जिस मंत्र का जाप करने जा रहे हैं, ओम ऐं ह्रीं श्रीं नमः सरस्वती भय नमः। यह माता सरस्वती का अत्यंत पवित्र और ज्ञानदायक मंत्र है। इस मंत्र में ऐं ज्ञान, बुद्धि और वाणी की शक्ति है। ह्रीं मन को पवित्र और स्थिर करने की ऊर्जा है। श्रीं सौभाग्य, कृपा और दिव्य तेज का बीज अक्षर है। और नमः सरस्वती भयः, देवी सरस्वती के चरणों में पूरी श्रद्धा के साथ सिर झुकाने का अर्थ है। इस मंत्र को सुनते समय मन शांत रखिए, अपना ध्यान अपनी सांस पर लाएं और बस पूरे भाव से माता सरस्वती की कृपा को अपने अंदर उतरने दीजिए। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। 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 ऐं ह्रीं श्रीं नमः
सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं
सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः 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 सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं
सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः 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 सरस्वती भयः नमः। ऐं ह्रीं श्रीं
नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं
ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः।
नमः सरस्वती भयः नमः ऐं ह्रीं श्रीं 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 नमः सरस्वती भयः नमः ऐं
नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं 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 नमः सरस्वती भयः नमः। ऐं
नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं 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 नमः सरस्वती भयः नमः। ऐं
सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः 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 सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं
नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं ह्रीं श्रीं नमः सरस्वती भयः नमः। ऐं
ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। ऐं ह्रीं श्रीं नमः सरस्वतीभ्यः नमः। प्रिय साधक, आपने अभी माता सरस्वती के इस मंत्र का अनुभव किया। कुछ क्षण अपनी शांति और मन की स्पष्टता को महसूस करें। यदि इस साधना ने आपको मन की एकाग्रता दी, वाणी में मधुरता लाई या सोच को शांत किया, तो कृपया इस वीडियो को लाइक करें और हमारे आध्यात्मिक परिवार से जुड़ने के लिए चैनल को सब्सक्राइब करें। आपके घर में ज्ञान, प्रकाश और सद्बुद्धि हमेशा बनी रहे। जय मां सरस्वती।